तेजसा चक्षुः प्राणेन सरस्वती वीर्यम् वाचेन्द्रो बलेनेन्द्राय दधुरिन्द्रियम् गोमादूषुणा सत्याश्वावद्यातमश्विना वर्ति रुद्रानुपाय्यम् न यत्परो नान्तार आदधर्षद्गृषन्वसु दुःशर्गो सोमर्त्यो रिपुः तान आवोढमश्विना रयिम् विशङ्गासन्दृशम् धिष्ण्यावरिभोविदम् पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञम् वष्टु धिया वासुः चोदयित्री सूनृतानाम् चेतन्ति सुमतीनाम् यज्ञम् दाधे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति इन्द्राया हि चित्रभानो सुता इमे त्वायवाः अन्वीभिस्तना पूतासाः इन्द्राया हि धिये शितो विप्राजूतः सुता वातः उपब्रह्माणि वाघताः इन्द्राया हि तूतूजान उपब्रह्माणि हरिवः सुते दाधिष्वनश्शनाः अश्विना पिबताम् मधु सरस्वत्या सजोषासा इन्द्रः सुत्रामा वृत्रः दुषन्ताग्नो सोम्यम् मधु ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ओम्।